श्रीगुरुभ्यो नमः हरिः ॐ अथ अन्नपूर्णास्तोत्रम् ॐ नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी नानारत्नविचित्रभूषणकरि हेमाम्बराडम्बरी मुक्ताहारविलम्बमानविलसद्वक्षोज कुम्भान्तरी काश्मीरागर्वासिता रुचिकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी योगानन्दकरी रिपुक्षय धर्मार्थनिष्ठाकरी चन्द्रार्कानलफासमानलहरी त्रैलोक्य रक्षा करी सर्वैश्वर्यसमस्तवाञ्छितकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी करी मातान्नपूर्णेश्वरी गौरी उमाशङ्करी कौमारी निगमार्थगोचरकरी करी ओङ्कार बीजाक्षरी मोक्षद्वारकपाटपाटनकरी। का काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मतन्नपूर्णेश्वरी दृश्यादृश्यप्रभुतवाहन करी ब्रह्माण्डभाण्डोदरी लीलानाटकसूत्रभेदनकरी विज्ञानदीपाङ्कुरी श्रीविश्वेश प्रसादनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी पूर्णेश्वरी उर्वी सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी वेणी नीलसमानकुन्तलधरी नित्यान्नेश्वरी सर्वानन्दकरी दशाशुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी आदिक्षां दिक्षान्त समस्तवर्णनकरी शम्भोस्त्रि भावाकरी त्रिजनेश्वरी त्रिलहरी नित्याङ्कुराशरुहरी कामाकाङ्क्षकरी जनोदयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी दर्वी स्वर्णविचित्ररत्नखचिता दक्षे करे संस्थिता वामे स्वादुपयोधरी सहचरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी दृशाशुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी चन्द्रार्का नलकोटिकोटिसदृशा चन्द्रांशुबिम्बाधरि चन्द्रार्काग्निसमानकुण्डलधरि चन्द्रार्कवर्णेश्वरी माला पुस्तकपाशसाङ्कुशधरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी क्षत्रत्राणकरी महाभयकरी माता कृपासागरी साक्षान्मोक्षकरी सदाशिवकरि विश्वेश्वरी श्रीधरी दक्षाक्रन्दकरी निरामयकरी करि काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता मे पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम् ओमिति श्रीमच्छङ्कराचार्यकृत अन्नपूर्णास्तोत्रं सम्पूर्णं जगदम्बार्पणमस्तु हरिः ॐ